साधुभ्यो मधुमथनांघ्रि भक्तिभाग्यः श्रौतेभ्यो विततमतेर्महानुभावम् वेदान्तं स्वयमिव बन्धमोक्षमूलं व्याचष्टस्फुटमथ कोऽपि को विदोत्र गोमत्यास्तटनिकटेच्छकीर्तिचन्द्रं विश्वज्ञं क्षितिपतिरन्त्यवर्णजन्मा विद्वेष्टा श्रुतिगुणसाधकं श्रुतीनां वाचालो वचनमुवाच वाग्मिवर्यम् उन्मत्तप्रलपितवन्नतद्धिमानं यद्वाक्यं व्यभिचरति क्वचित्फलेऽत्र दृष्टान्तो भवति तदप्रमाणतायां सर्वेषां श्रुतिवचसाञ्च सर्वथेति वेदोक्तं फलमलमाप्यतेऽधिकारात् इत्युक्तो तनुमनसाभ्यधत्तधूर्तः योग्यत्वे सति न हि दृश्यतेऽधिकारी न तस्यात् सखरविषाणवत्सदेति आक्षेपं तमसः मानवोच्यमानः सद्योऽसौ निजकरपल्लवद्वयेन आदायौ व्यतनुत बीजमोषधीनां सूक्तेनाङ्कुरदलपुष्पबीजसृष्टिम् व्याख्याता निशि स कदाचन प्रदीपे संशान्ते पुनरपि वाचयां बभूव शिष्यान् स्वान् पुरुकरुणां बुधिर्निजाङ्घ्रेः अङ्गुष्ठस्फुटनखरान्तरोचिशैव तीर्थार्थं पृथुतरवप्रपातिवाराम् धाराणां रयसहनक्षमां महेक्षः आनीतां दशशतकुम्भिरत्यशक्त्या प्रेक्ष्योचे विपुलशिलां क्वचित् समुक्तां लोकानामुपकृतये कुतः शिलेयं निन्येनो इति जनता जगाद तत्र नेतारो यति वरमानमानहीमां भीमश्चेदिह यततेन येन वेति निन्येतां गिरिमिव वानरीकृतात्मा लीलावत्करकमलेन सोमलेन तत्रापि न्यधिततयास्य सूच्यतेलं तत्तुङ्गां ननु निकषाधुनापि कर्म सङ्घातैरधिकथनैरलं कृताध्वा शिष्याणां यतमनसामुतेतरेषां यत्रामा वसति तिथा विनेन चन्द्रः तत्रासौ सकलमतिः ससार सिन्धुम् आर्द्राङ्गाः सपदि निमज्जनात् सरस्यां कण्वस्य द्विजवृषभस्य वल्लभायां तत्रायं खरकिरणोपरागहेतोः ग्रामीणा अपि सकलाः स बालवृद्धाः सर्वज्ञं सपरिजनं समीक्षमाणाः फुल्लाक्षास्मितवदनाः शुभाननन्दुः दौर्मुख्यं दधत उतापरे निनिन्दुः नाश्चर्यं द्वयमपि तत्स्वभावतन्त्रम् मामैनं भुवनगुरुं विनिन्दतेत्थम् निर्भत्स्याभ्यपततिवोत्तरङ्गहस्तः संशोभी घन घन घोष घोरवेशः संरम्भी खलदमनाय सिन्धुराजः सम्मोदात्तरलतरोद्धृताभिगामी गम्भीरस्वरनुतिमान् शुभेन हासः वीच्यङ्गैरधिकतरैरिहाधिवेलम् मध्वाय प्रणतिमिवौ व्यधात् समुद्रः गोलीलास्वतिशयिनावगाधभावात् नोल्लङ्घ्यौ विविधगुणप्रकाशरत्नौ मध्वाब्धी परममतेः प्रियं जनानां लावण्यं न तु जलधेरयं विशेषः अम्भोधेस्त्वरिततरोर्मि पाणिवृष्टे
स्वच्छेसौ विकटतटासने निषण्णः व्याचख्यावति चिरमैतरेय शाखा सूक्तानि प्रभुरति सुंदर प्रकारम् गाम्भीर्यात् स्वनमधरीकरोति सिन्धोः श्राव्यत्वं वहति तथाप्यहो स्वनोऽस्य पूर्णेन्दु प्रभवदनः क एष धन्यो मत्वेत्थं जनजलधिस्तमाशु पर्ययीत् वेदानां समुचितभाववाददक्षं ये वेदद्विषमिममूचिरे महर्ष्याः धिग्धिक्तानिति जनता जगाद तत्र स्वाश्चर्यात् किल कलिताञ्जलिर्नमन्ति सन्मानं विपुलहृदे विधाय भक्त्या बिभ्राणाश्चरणरजोऽस्य देवसेव्यम् तत्स्नानादधिकशुचौ नदाधिराजे सस्नुस्ते द्विजनिकराः प्रशस्तकाले कल्लोलैः करिनिकरैरिवानिवार्यैः उल्लोलैर्जननिकरान्निपातयद्भिः आक्रान्ताः प्रबलतरैश्च लोड्यमाना हास्यत्वं प्रययुरुदन्वतीह नैके मज्जन्तं पृथुलहरिनिगूढमूर्तिं सम्पूर्णप्रमतिमसज्जनो जहास यो लोकत्रयविजयी गुरुः प्रसिद्धः सोऽयं हा पतति लघूर्मिलीलयेति नीचानामवचवचांस्य जीगणन्नो दभ्राणां शुभितकराण्यदभ्रसङ्ख्यः क्रोष्टूनां शकलकलप्रदं विरावं पञ्चास्यो न हि गणयेदुदारवीर्यः जन्मस्थित्यवसितिदायिनं कटाक्षं लोकानामघटयदम्बुधौ बृहद्धीः आक्रान्तोऽधिकगुरुणा सतेन तावत् मुञ्चन् सञ्चलनमभूत्तटाकदेश्यः इत्याद्यैरपि चरितैरनन्यसाध्यैः नस्थेष्ठां बहुमतिमाप दुर्जनोऽस्मिन् विद्वेषं व्यधित पुनर्निरस्तभाग्ये तस्मिन् दुर्मनसि तदेव शोभनं स्यात् सम्प्राप्तं सहसहजेन गण्डवाटं स्वोजः सम्प्रकटन आदिशद्विशङ्कम् शुश्रूषामयमुचितो विधातुमीशत् लोकानामिति वचसा परीक्षकाणाम् श्रीकान्तेश्वरसदनेन यत्किलैको यस्त्रिंशन्नरवरनीतकेतु यष्टिम् आहत्या गुरुगदयैव नारिकेलात् यो लेभे तरलतरात् फलानि कामम् एतादृग्बलविभवः स तस्य कण्ठम् तज्ज्येष्ठोऽप्यभित उभौ समं गृहीत्वा निष्पेष्टुं परममवापतुः प्रयत्नम् सङ्घर्षात् क्रमपरिवर्धमानतैष्ण्यम् आस्विन्नावलसतरौ गुरोर्नियोगात् छत्राग्र्या निलमहितौ च तावुभाभ्याम् मुक्त्वा यः कठिनतरत्वचं शिरोधिं पर्याय स्फुटवचनान्निपेत तुःकौ आश्वस्तौ शुचिहृदिमावनूनमानौ उद्धर्तुं समगददङ्गुलीं धरास्थाम् सङ्गृह्य प्रसभरसादति प्रयत्नौ सामर्थ्यं ययतु रिमौनकम्पने स्याः निर्यत्नं वटुमधिरुह्य मन्दहासी सप्रायादिह परितोन्द्रसिंहगेहम् ऐश्वर्यैर्किलघिमादिकैरुपेतो मध्वोऽभूत् त्रिभुवनचित्ररत्नराजः पञ्चाशन्नरपनरोपनीतमात्रां यो वार्क्षीं ग्रहमधिरोहिणीं निनाय सव्याख्यास्वरदमनाय पूर्ववाटो निर्देशाद्व्यधितगुरोर्गलप्रपेशम् स्विन्नेऽस्मिन्नपि यतमान आग्रहोऽग्रे
प्राच्या तत् प्रवचन निस्वनोति रेजे उद्धर्तुं विपुलरंगुलीं च नालं सोभूदित्यजनि कुतूहलं जनानां पर्यैक्षी प्रभुरितरैः शिवाग्निपूर्वैः नोपैक्षी प्रबलतरैस्तथा प्रयत्नैः नावैक्षी क्वचिदपि शक्त्यपूर्तिरस्मिन् उत्प्रैक्षी स्वयमपि भीम इत्यवश्यम् लेखिन्या मुहुरपि न ह्यकृष्यमाणम् नाप्येकं तनुरुहमस्य तूदपाटी नासाग्रे मृदुनिकृतैश्च मुष्टिघातैः नास्येन्दोरतिबलिभिः प्रसन्नतासी पञ्चास्यश्वभिरिव वैवहीनसारैः अम्बोधिर्नद सरिताम् जलैरिवाल्पैः खद्योतैरिव तरणिर्विडम्बयन्नृ प्रत्यर्थिस्वसमनरैर्व्यवाहरत्सः पारन्ती सुरसदनम् विशालसंवित् सम्प्राप्तः खलु सुचिरान्निवेद्यहीनम् ग्राम्याग्र्यक्षितिपतिभिर्दिनार्धमात्रात् तद्भूतिर्व्यधितसभूतबल्यनल्पाः भीमत्वे सह सहजैः प्रतिष्ठितः प्राक् पञ्चात्मा मुररिपुरञ्चितो यदत्र पाञ्चाल्या बलिसलिलम् समम् ददत्या सोऽस्मार्षीत्तमिममथ प्रपूज्य पूज्यः आयास्यन् किल सरिदन्तराख्यदेशम् ग्रीष्मे निर्जलमिह शुश्रुवांस्तटाकम् तत्काले परमभिवर्षयन्घनौघम् तत्पूर्त्यै व्यथितकुतूहलम् जनानाम् दुर्मन्त्रैः खलपटलैः प्रचोद्यमानो ग्रामेशो वृषलपतिः प्रहर्तुमेनम् सम्प्राप्तस्तत उतयान्तमीक्षमाणः रोद्यन्तम् रविमिव विस्मितो न नाम क्षेत्राग्र्यम् त्रिभुवनवैद्यनाथनाथम् प्रस्थाय प्रचुरतरान्तरः प्रभावी श्रीकृष्णामृतपरमार्णवाभिधानाम् चक्रे सद्वचनततिम् स्वभक्तभूत्यै सग्रामम् परमभियात उच्चभूतिम् विद्वांसः क्व कुहरकूपदर्दुराभाः इत्यूचे मदमतिमानिनोऽखिलज्ञम् मन्यस्य क्षपयितुमेव तज्जनस्य सर्वज्ञोऽप्ययमधिकम् न यज्ञभङ्गीम् संवित्ते यतिरिति बद्धनिश्चयोऽसौ आभान्तम् परिषदि मत्सरादपृच्छत् कर्मार्थश्रुतिगहनार्थखण्डभावम् छन्दोऽभ्यश्च्युतरससङ्ग्रहप्रवीणान् षष्ठेऽह्नी प्रतिविहितान् प्रजाधिपेन नाराशंस्य चरमचारुमन्त्रभेदान् ऊचेऽसौ तमभिदद्विसंशयांशः पाण्डित्यम् परममवेक्ष्य तस्य तादृक् सङ्घर्षात् क्षुभितमना विपक्षसङ्घः नार्थस्यादयमिति वर्णयन्नथ त्वम् तम् ब्रूहीत्युरुमतिनेरितो द्रवद्राक् सोऽपृच्छत्तमथ महाह्वयोपसर्गा यत्रोक्तामनुचरणोपसृज्य रूपाः तस्यार्थम् वचनचयस्य तम् ब्रुवाणः स्थैर्यार्थम् सपदि सलेखयाम् बभूव सम्पूर्णम् शशिनमिवोदितम् कृशश्वा चुक्षोभाशुभनिकरो निरीक्ष्यमध्वम् प्रत्यर्थी स्वयमिति दूरतोऽभिधावन् किम् तेन क्षतममृताकरस्य तस्य निःस्वानाम् कतिपयभुक्तियुक्तभक्तम् भक्तानाम् व्यधितचतुर्गुणम् दयालुः भुङ्क्ते स्म त्रिदश नरोपभोज्यमन्नम् सम्प्रीत्यै सधनवताम् बृहत्प्रबोधः वृष्ट्यादेः स नियमनादिचक्र एतत्
चित्रं किं भुवन नियामके समीरे अप्येवं भुवन गुरोः कृतानुवादः कृत्येषु प्रवर इतिह वर्णयामः इत्यूचे धरणि सुरेण केवलं नो माध्वीयं विविध कथा कथासु मान्या साक्षादप्यमरवरैरुदीर्यमाणा गंधर्वैर्द्युसदसि तन्मुदे जगेसौ तां पद्य प्रणिगदितां तु मूर्छयित्वा तानानामुचिततयात्त पञ्चमाद्याः गांधारं द्युविषयमुज्ज्वलं सृजन्तो ग्रामं ते प्रजगुरकाकिकम्रकण्ठाः आनम्रैः सुमुकुटमौनिभिः कराग्रैः आताम्रैः प्रतिकलितैस्मितैर्मुखाब्जैः आश्राविस्थिरतरभक्तिभिः सुरेन्द्रैः तद्गीतादशधिषणार्यवर्यचर्या गीर्वाणैर्विजयमहोत्सवस्य पूजाम् कुर्वाणैरविरलसंविदस्तदानीम् विस्मेरैर्मुनिनिकरोपदेवयुक्तैः सुस्मेरैरथतमवेक्षितुम् प्रजग्मे आदर्शं गुणगणदर्शने मुरारेः सच्छास्त्रं रचितमनेन वर्णयन्तः प्रद्योतैरुडुपदवीं प्रसादयन्तः प्रैक्षन्त प्रचुरमनोविलासमेते नाकीन्द्रास्तमवनिभागमावसन्तम् सुश्लोकैरपि भुवनानि भूषयन्तम् नेमुःखादुपनिषदं तदैतरेयीं व्याख्यान्तं विविधविशिष्टशिष्यमध्ये श्रीमन्तं शशिवदनं कुशेशयाक्षं गम्भीरस्वरमतिदिव्यलक्षणाढ्यम् पश्यन्तः स्वगुरुमथार्चयन् कृतार्था वाण्या तं हरिरतिपूर्णकाममेते अहरो दुरागमतमस्वगोगणैः अकरोर्मुकुन्द गुणवृन्द दर्शनम् अजयश्चतुर्दश जगन्ति सद्गुणैः शरणं गुरो करुणयापि नो भवेः नमस्ते प्राणेश प्रणत विभवायावनिमगा नमः स्वामिन् राम प्रियतम हनूमन् गुरुगुणा नमस्तुभ्यं भीम प्रबलतम कृष्णेष्ट भगवन् नमः श्रीमन् मध्व प्रदिश सुदृशं नो जय जया इति निगदितवन्तः तत्र वृन्दारकेन्द्राः गुरुविजयमहन्तं लालयन्तो महान्तम् वृषुरखिलदृश्यं पुष्पवारं सुगन्धं हरिदयितवरिष्ठे श्रीमदानन्दतीर्थे इति श्रीमत्कविकुलतिलक त्रिविक्रमपण्डिताचार्यसुत श्रीनारायणपण्डिताचार्य विरचिते श्रीसुमध्वविजये महाकाव्ये आनन्दाङ्के षोडशः सर्गः ओ